द्वितीयोऽध्यायः। संजय उवाच तं तथा कृपयाभीष्टमश्रुपूर्णाकलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मलम् इदं विषमे समुपस्थितम् अनार्य दुष्टमः स्वर्गम् अकीर्तिकरमर्जुन। क्लैवं मास्मगमः पार्थ नैतत्ययोपपद्यते क्षुद्रं हृदयद्रौवल्यं त्यक्त्वतिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन। ईशोभिः प्रतिरक्ष्यामि पूजाः वरिसूदन। गुरो न हत्वा हि महानुभावान् श्रेयों भक्तुं भैक्ष्यमपि ह्यलोके। हत्वाथ कामास्तु गुरूनेव भुञ्जीय भोगान् रुधिरप्रदिग्धान्। न तद्विद्म कतरोन्न गरीयो यद्वा जयेम यदि वा न जयेयुः। यानेव हत्वा न जिजीविषाम स्तेव स्थिता प्रमुखे धृतराष्ट्रा। कार्पण्यदोषोपहत स्वभाव पृच्छामि त्वं धर्मसम्मूढचेता। यस्येह सन्निश्चितं भूयिस्तन्मे शिष्यस्तेऽहं साधिमं त्वं प्रपन्नं। न हि प्रपश्यामि ममापनुद्यात् यशोकमुच्छोषणमिन्द्रियाणाम्। अवाप्य भूमा वशपत्नवृद्ध्यं राज्यं सुराणाम् अपि चाधिपत्यम्। संजय उवाच एवं मुक्ता ऋषिकेशं गुडाकेश परन्तप। न यस्य इति गोविन्द मुक्त्वा तृष्णी बभूव। तमुवाच ऋषिकेश प्रहसन्निव भारत। सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अस्वस्यानन्वशोचस्तं प्रज्ञावादांश भाषसे। गतासु न गतांशुंश्च नानुशोचन्ति पण्डिताः। न तेवाहं जातु नाशं न त्वं नेमे जनाधिपः। न चैव न भविष्याम सर्वे वयमतः परं। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा। तथा देहान्तरप्राप्ति धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः। आगामापायिनो नित्या स्ताङ्तितिथ्यश्च भारत। यं येन व्यथयन्त्यन्ते पुरुषं पुरुषस्सव। समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते। नासतो विद्यते भावो नाभावो विद्यते सतः। उभयोरपि दृष्टन्त स्तन्नो यस्त्वत्तदर्शिभिः। अविनाशी तु तद्विद्धि येन सर्वं इदं ततं। विनाशमवयिष्यास्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहा नित्यशोक्ता शरीरिणः। अनाशीनो प्रमेयस्य तस्माद्युध्यस्य भारत। य येनं वच्चि हन्तारं यस्यैनं मन्यते हतम्। उभौ तौ न विजानीतो नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयो। अजो नित्यः शाश्वतयो पुराणो न हन्यते हन्यमाने शरीरे। वेदाविनाशिनं नित्यं जयेनमजमव्ययम्। कथं स पुरुषः पार्थ कं घातयति हन्तिकम्।
वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयं वदाहोऽयम् अक्लेद्यं शोष्य एव च नित्यः सर्वगतः स्थाणुम् अचोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्यो य उच्यते तस्माद्देवं विदित्वेन नानुशोचन्तिमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवं मृत्युं ध्रुवं जन्म मृतस्य च तस्मात् अपरिहायते न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनानैव तत्र का परिदेवना। आश्चर्यवत् पश्यति कश्चिदेन आश्चर्यवत् तथैव चान्यः आश्चर्यवच्चैनमन्नो शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यम् अबोध्ययं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धम्यादियुद्धच्छन्यत् क्षत्रियस्य न विद्यते जदृच्छया चोपपन्नं स्वर्गद्वारम् अपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेतमिमं धम्यं संग्रामं न करिष्यसि तथा स्वधर्मकीर्तिं च हित्वा पापम् अवास्यसि अकीर्ति चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य च कीर्ति मरणादितिरिच्यते भयद्रणादुपरतं मत्स्यन्ते तं महारथः येषां च त्वं बहुमतो भूत्वा दास्यसि लाघवम् अवाच्य वादांश्च बहून् वदिष्यन्ति तवाहितः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किं हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीं तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभो जयाजयौ ततो युद्धाय युज्यस्य नैवं पापम् अवाप्स्यसि एषा ते विहिता सांख्ये बुद्धियोगे मां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धि रेकेह कुरु नन्दन बहुशाखाहयन्ताश्च बुद्धय व्यवसायिनां यामिमां पुष्पितां वाचं प्रबध्यन्त विपश्चितः वेदवादरतः पार्थ नान्यदस्तीति वादिनः कामात्मानं स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्चर्यं गतिप्रति भोगैश्चर्यं प्रसक्तानां तया परुतचेतसां व्यवसायात्मिका बुद्धि समाधौ न विधीयते
त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो ऋजोगोख्यमात्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके सर्वान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोऽस्तकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यो समे भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्निच्छ कृपणः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृते दुष्कृते तस्माद्योगाय युज्यस्य योगकर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्तं पदं गच्छन्त्यनामयं यदा ते मोहकलिलं बुद्धिव्यतीतरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिभिः प्रतिपन्ना ते यदा तस्यसि निश्चला समाधावचला बुद्धि तदा योगम् अवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशवः स्थितधि किं प्रभाषेत किमासीत व्रजेत किं। श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थो मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्यद्वच्यते दुःखेषु अनुद्विग्नमनः सुखेषु विगतस्पृहः वीतरागभयक्रोध स्थितधीर्मुनिरुच्यते यः सर्वत्रार्णविस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दन्ति न दृष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कुर्मङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। विषयान् विनिवर्तन्ते निराहारस्य देहिनः रसवर्ज्यं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यतो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रशमं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्य इन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंस सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवशैर्विधेयात्मा प्रसादम् अधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्यासु बुद्धिपर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावो यतः शान्ति अशान्तस्य कुतः सुखम्। इन्द्रियाणां विचरतां यन्नो विधीयते तदस्य हरति प्रज्ञा वायुर्नावम् इवाम्बसि तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां
तस्यां जागर्ति संयमे यस्यां जाग्रति भूतानि सा निशा पश्यतो मुनेः आपूज्यमानम् अचलं प्रतिष्ठं समुद्रमाप प्रविशन्ति जलवत् तद्वत् कामायं प्रविशन्ति सर्वे शशान्तिमाप्नोति न कामकामी विहाय कामान् सर्वान् पुमांश्चरन्ति निःस्पृहः निर्ममो निरहङ्कार शशान्तिम् अधिगच्छति एषा ब्राह्मीस्थितिः पार्थ नैनं प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमुच्यति। हरि ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः।